मणिना भूषितो सर्पः किमसौ न भयङ्करः
शोषयति मारुतः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। सर्वतीर्थमयी माता, सर्वदेवमय पिता, मातरं पितरं तस्मात् सर्वयत्नेन पूजयेत्। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन, मा कर्मफलहेतुर्भूत् मा ते सङ्गोऽस्त्व कर्मणि। परित्राणाय साधूनां विनाशाय च दुष्कृतां, धर्म संस्थापनार्थाय संभवामि युगे युगे। धर्म एव हतो हन्ति, धर्मो रक्षति रक्षितः। तस्मात् धर्मं त्यजामि, मानो धर्मो हतो अग्निः। वासांसि जीर्णानि यथा विहाय, नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णा, अन्यानि संयाति नवानि देहि। सुखार्थी न कुतो विद्या, नास्ति विद्यार्थिः सुखम्। सुखार्थीवत् त्यजेत् विद्यां, विद्यार्थिवत् त्यजेत् सुखम्। नाभिषेको न संस्कारः, सिंहस्य क्रियते नृगे। विक्रमाजितराजस्य स्वयमेव मृगेन्द्रता। आलस्यस्य कुतो विद्या, अविद्यस्य कुतो धनम्। अधर्मस्य कुतो मित्रम्, अमित्रस्य कुतो सुखम्। सुखस्य मूलं धर्मः, धर्मस्य मूलम् अर्थः, अर्थस्य मूलं राजस्य, राजस्य मूलम् इन्द्रियजयः। येषां न विद्या न तपो न दानं, ज्ञानं न शीलं न गुणो न धर्मः, ते मर्त्यलोके भुवि भारभूता। मनुष्यरूपेण मृगश्चरन्ति, उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथे। न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगा। पुस्तकस्था तु या विद्या, परमहंसस्तनभिमनं। कार्यकाले समुत्पन्ने, न सा विद्या न तद्धनम्। योगस्थः कुरु कर्माणि, सङ्गं त्यक्त्वा धनञ्जयः। सिद्ध सिद्धो समो भूत्वा, समत्वं योग उच्यते। ॐ दिवो शान्तिः, अन्तरिक्षं शान्तिः, पृथिवी शान्तिः, आपः शान्तिः, औषधयः शान्तिः, वनस्पतयः शान्तिः, विश्वदेव शान्तिः, ब्रह्मा शान्तिः, सर्वं शान्तिः।